चतुष्पतिः ओम शांति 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 हस्तशीर्षा पुरुषः सहस्राक्ष सहस्रपात् तथोऽपि विश्वदानत्वा अत्यधिष्ठितशाङ्कुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यश्च भव्यम् भूतानुतत्त्वशेषाणः यदन्नेनातिरोहणि एतामानस्य महिमा अधोऽध्यायास्य पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि ॐ सहस्रशीर्षः पुरुषः सहस्राक्षसहस्रपात् सभोधिं विश्वदानत्वा अत्यधिष्ठितशाङ्कुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यश्च भव्यम् तामृतत्वशेषाणः यदन्नेनातिरोहति एतामानस्य महिमा अथोऽध्यायास्य पूर्या पादोऽस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि आप्यायस्व सुमेतु देवेश्वरस्वमनुष्ठियम्